प्रिया छात्राः, संस्कृत ईपीजी पाठशालायां अत्र भवतां समेषां स्वागतं व्याहरामि। अहं प्रभुनाथ द्विवेदी, आचार्यचरः, संस्कृत विभागे महात्मा गांधी काशी विद्यापीठं वाराणसी। अद्य आचार्य वामन कृतं यत् काव्यालंकार सूत्रं इति ग्रंथः वर्तते, तस्य प्रथमाधिकरणे यो प्रथमोऽध्यायः, तस्य वस्तु भवतां समक्षं प्रस्तौमि। एष आचार्य वामनः भामहस्य दण्डिनश्च पश्चाद्वर्ती आचार्यो वर्तते, किन्तु अयं क्रांतिकारी आचार्यः, यतो हि अनेन श्लोक अथवा कारिका पद्धतिं विहाय स्व सिद्धांतं प्रतिपादितुं सूत्र पद्धति स्वीकृता। मन्ये एष एकः अद्भुतः प्रयोग आसीत्, यतो हि अतः पूर्वं काव्यशास्त्रे न केनापि सूत्रपद्धति अवलंबिता। वैदिके वाङ्मये दार्शनिके प्रस्थाने सूत्रपद्धति तु अवलंबिता आसीत्। यथा भवन्तः जानन्ति, आपस्तम्भसूत्रं वर्तते, कल्पसूत्रं वर्तते, गृह्यसूत्रं वर्तते, शुल्भसूत्रं वर्तते, कामसूत्रं वर्तते, पाणिनेयः व्याकरणसूत्राणि वर्तन्ते। अतश्च कौटिल्यस्य अर्थशास्त्रमपि सूत्रपद्धतौ निबद्धम् अस्ति। अनेन आचार्यवामनेन सूत्रपद्धतिं स्वीकृत्य एका नवीना पद्धतिः प्रवर्तिता। सूत्रं हि सारवचनं भवति, अत एव स्वाभाविकरूपेण आचार्यवामनः स्वीयं काव्यालङ्कारसूत्रं कविप्रिया इति वृत्त्या मण्डितम्। इयं तस्य स्वोपज्ञा वृत्तिः वर्तते। अनया वृत्त्या तेन सूत्रस्य अर्थाः स्पष्टीकृता। अपरमपि एकं वैशिष्ट्यं वर्तते आचार्यवामनस्य, स सौन्दर्यम् अलङ्कारः इति सूत्रयित्वा अलङ्कारस्य व्यापकत्वं सङ्केतयति। यतो हि सौन्दर्यन्नाम सुन्दरस्य भावः, सर्वं सौन्दर्यं ग्राह्यं भवति, अत एव काव्यम् अपि सौन्दर्यवशादेव ग्राह्यं भवति। अनेन सूत्रेण यदिदानीं सौन्दर्यशास्त्रम् इति समस्ते विश्वे डिम्डिम् घोषः श्रूयते, तस्य सौन्दर्यशास्त्रस्यापि प्रवर्तकः आचार्यवामन एव। अपरमपि अनेन एका विशिष्टा कृतिः कृता, यत् पूर्वतः स्वीकृताः या रीतयः सन्ति तासु एका अतिरिक्ता पाञ्चाली इति रीतिः अनेन नियोजिता। अत्र अस्मिन् पाठ्यांशे प्रथम अधिकरणस्य प्रथमोऽध्यायः मया गृहीतः। अयं प्रयोजनस्थापना इति वामनेन संगितः। अस्मिन् अध्याये स आदौ मङ्गलाचरणं, ततः काव्यस्य ग्राह्यत्वं इति विषयं स्वीकृतवान्। ततश्च अनेन काव्यस्य किं प्रयोजनं भवति इत्यपि निरूपितम्। लघुतमोऽयम् अध्यायः, यतोहि अस्मिन् अध्याये केवलं पञ्चसूत्राणि एव निबद्धानि। आदौ मङ्गलविधानस्यापि प्रयोजनं भवत्येव।
तत्तु प्रारब्धस्य कार्यस्य निर्विघ्न समाप्तिस्तथा चाध्येतॄणां श्रोतॄणां वा निष्प्रत्यूहानुशीलन श्रवण लाभ एतन मंगलाचरणं वस्तुतो वृत्तिग्रंथस्य न तु सूत्रग्रंथस्य। सूत्रग्रंथस्य मंगलाचरणं प्रथमं सूत्रमेव वस्तुनिर्देशात्मकं इति मन्यते। वृत्तिग्रंथस्य इदं मंगलाचरणं नमस्कारात्मकं वर्तते। वामनेन कविप्रिया वृत्तिर्विधीयते इति वस्तुसूचनया वस्तुनिर्देशात्मकत्वम् अपि घटते अत्र। अथ आचार्यवामनकृतं मंगलाचरणं एवं विद्यते। प्रणम्य परमं ज्योतिर्वामनेन कविप्रिया काव्यालङ्कारसूत्राणां स्वेषां वृत्तिर्विधीयते। वामनः काव्यालङ्कारसूत्राणां कर्ता प्रज्ञावान् मेधावी प्रतिभाशाली परं विद्वान् पुरुषः कश्मीरवासी यस्य अन्यत् किमपि अभिज्ञानं नाविष्कृतम् अधुनापि केनचित् विदुषा। विचित्रं खलु इदं नाम वामन इति। स्यादियं पूज्य पुराणपुरुषावतारं बलिच्छलन देह मनुस्मृत्य अथवा प्रांशुलभ्य फले लोभाद् उद्बाहुरिव वामनः इति कविकुल गुरोः आत्मानं प्रति ताम उक्तिं स्वीकृत्य गर्वनिराकरणाय अखर्वमपि वपुः विनम्रतया खर्वत्वं प्रापयन् यदृच्छया आरोपितम्। अत्र तृतीया विभक्ति प्रयोगोपि कर्तृत्वाहंकार निरसनार्थं प्रतीयते। अयं वामनः परमं ज्योतिः प्रणमति। प्रणमन विधिं निर्वर्त्य वृत्तिस्तेन विधीयते निर्मीयते। का च सा वृत्तिः? कविप्रिया इति। कवये कविभ्यः वा प्रिया इति कविप्रिया। कविरपि लौकिको अलौकिको वा अलौकिकः कविस्तु स्वयं ब्रह्म कविर्मनीषी परिभूः स्वयंभूः इति ईशोपनिषत् वचनात् कविः ब्रह्मवाचकः। तस्मै ब्रह्मणे प्रिया अथवा ये कवयो वामनस्य परवर्तिनः तेभ्यः प्रिया। ये काव्यालङ्कारसूत्राणाम् अवबोधने वृत्तिसहायाः शक्ताः भूत्वा प्रसादम् उपगमिष्यन्ति इति प्रियता हेतुः। कीदृशानां काव्यालङ्कारसूत्राणां? स्वेषाम् इति। एतानि काव्यालङ्कारसूत्राणि ममैव न तु अन्येषाम्। एवं सूत्राणां सा स्वकं कर्तृत्वं विज्ञापयति प्रमाणयति वा? सूत्राणि तु वामनेन निर्मितानि एव। वृत्तिरपि तेनैव निर्मीयते। अत्र ध्यातव्यम् इदं तथ्यं यत् स्वोपज्ञवृत्तिनिर्माणम् अपि वामनाद एव प्रारभते। वामनो न कमपि प्रसिद्धं देवं प्रणमति। कं प्रणमति? परमं ज्योतिः प्रणमति। किं नाम तत् परमं ज्योतिः? तत्तु शब्दाह्वयं ज्योतिः। उक्तमेव आचार्यदण्डिना काव्यादर्शे। इदमन्ततमं कृष्णं जायेत भुवनत्रयं यदि शब्दाह्वयं ज्योतिः आसंसारं न दीप्यते। एवं हि तत् परमं ज्योतिः शब्दब्रह्मैव। इदं परमं ज्योतिः अर्थात् शब्दब्रह्म वामनो दण्डिनो गृह्णाति। इदं ब्रह्मशब्दैव प्रतिपाद्य विषयानुरूपं वामनस्य अभीष्टं परमं दैवतं तदेव प्रणमति वामनः। इत्थं वामनः शब्दब्रह्मण उपासको नान्यस्य कश्चित् देवस्य। मंगलाचरणे ईदृशः प्रयोगः सूचयत् यद् वामनः काव्ये शब्दस्य प्राधान्यं स्वीकरोति। यद्यपि सः काव्यस्य शब्दार्थमयत्वं प्रतिपादयति किन्तु प्राधान्यं शब्दस्यैव। यतोहि शब्दार्थयोर्नित्यसम्बन्धत्वात् यत्र शब्दस्तत्रार्थोऽपि जलवीचिवत् शब्दार्थयोरभेदत्वम्। इत्थम् इदं मङ्गलाचरणं नमस्कारात्मकं वस्तुनिर्देशात्मकं चेति पुष्टम्। अथ अग्रे आचार्यवामनः काव्यस्य ग्राह्यत्वविषये स्वमतं प्रतिपादयति। काव्यस्य ग्राह्यत्वम् इति स्वेषाम् अलङ्कारसूत्राणां प्रथमं सूत्रं निबध्नाति आचार्यवामनः काव्यं ग्राह्यम् अलङ्कारात् इति। अत्र वृत्तिस्तु काव्यं खलु ग्राह्यम् उपादेयं भवति अलङ्कारात्। काव्यशब्दोऽयं गुणालङ्कारसंस्कृतयोः शब्दार्थयोर्वर्तते। भक्त्या तु शब्दार्थमात्रवचनोत्र गृह्यते अधुना विमृश्यते काव्यम् इति। किं नाम काव्यं यद् अलङ्कारात् ग्राह्यं भवति? कवनं कवनीयं वा काव्यं? कवयतीति कविः तस्य कवेः कर्म काव्यं। लोकोत्तरवर्णना निपुणकविकर्म काव्यम् एवं
अन्याश्च काव्यम् इत्यस्य निष्पत्तयः व्युत्पत्तिस्तु कवि इति शब्देन अण्यत् प्रत्यय कृते काव्यम् व्युत्पद्यते चारुता शाली शब्दार्थ युगलम् काव्यम् इति रूढोर्थः एतत् काव्यम् खलु ग्राह्यम् उपादेयम् भवति अलंकारात् यद् वस्तु उपादेयम् न भवति तत् कथम् ग्राह्यम् स्यात् उक्तं हि किं कवेस्तेन काव्येन किं काण्डेन धनुष्मतः परस्य हृदये लग्नं न घूर्णयति यच्छिरः अनेन काव्यस्य ग्राह्यत्वं सुस्पष्टं जातम् अनुपादेयं वस्तु लोके अग्राह्यमेव भवति निर्मूल्याम् अपि वन्ध्यां गावं को गृह्णाति एवमेव लक्षणहीनः काव्यजातिभरः शब्दनिचयः कस्मै सहृदयाय रोचते श्रोतृपेयं हृदयानन्दकरं चमत्कारकारिपदशय्यामयं काव्यम् एव ग्राह्यम् उपादेयम् इति सहृदयपक्षः ये साहित्यबोधविहीनाः शुष्कहृदया नरास्तेषां कृते काव्यम् अकाव्यं किमपि न भवति अतो ग्राह्यत्वं काव्यस्य तु सहृदयापेक्षि एव अरसिकेषु कवित्तनिवेदनं शिरसि मा लिख मा लिख मा लिख इति व्यवहारः बालानाम् एव शर्करोपलखण्डाग्राह्या नेतरेषां किं ग्राह्यं किम् अग्राह्यम् इत्यत्र विवेकधियो अलम्भावभरानराः सहृदया नैव मोह्यन्ति अतो अत्र वामनेन प्रयुक्तं ग्राह्यम् इति पदं न निरपेक्षम् अपि तु सहृदयकाव्यज्ञसापेक्षम् इति अलं विस्तरेण अतः परं यत् काव्यम् अलङ्कारात् ग्राह्यं तस्य काव्यस्य किं स्वरूपम् इति आचार्यवामनः काव्यस्य स्वरूपं प्रतिपादयति आचार्यवामनः प्रसङ्गतः काव्यस्य स्वरूपम् आख्याति काव्यशब्दोऽयं गुणालङ्कारसंस्कृतयोः शब्दार्थयोर्वर्तते इति यत् काव्यं सूत्रे अलङ्कारात् ग्राह्यम् इत्युक्तं तमेव काव्यशब्दं विशदयति काव्या काव्यम् इति तृषुलुङ्गेषु काव्यशब्दस्य पृथक् पृथक् अर्थाः कोशेषु प्रसिद्धाः किन्तु नात्र काचिद् विप्रतिपत्तिः यतो हि प्रकरणगृहीतं मुख्यार्थं सिद्धान्तसिद्धम् अत्र प्रयुक्तं काव्यं नपुंसकलिङ्गे पठितम् अतो नायं काव्यः सुरगुरु शुक्राचार्यो नेयं च काव्या प्रज्ञासखी वा इदं काव्यं गुणालङ्कारसंस्कृतं शब्दार्थयुगलं शब्दार्थौ सहितौ काव्यम् इति आचार्यभामः शरीरं तावदिष्टार्थव्यवच्छिन्ना पदावली इति आचार्यदण्डी वामनः प्रथमं भामहस्य कथनं संस्करोति काव्यशब्दोऽयं शब्दार्थयोर्वर्तते न केवलं शब्दार्थयोर् अतिव्याप्तिदोषत्वात् अतः किं प्रकारयोः उच्यते गुणालङ्कारसंस्कृतयोः गुणैर्माधुर्यप्रमुखैः अलङ्कारैर्यमकोपमादिभिश्च संस्कृतयोः अलङ्कृतयोः इत्यर्थः इमे सोमा अलङ्कृता इतिवत् शब्दार्थौ ते शरीरम् इति काव्यपुरुषं प्रति काव्यमीमांसाकारो राजशेखरः प्रोक्तवान् वामनस्तस्मात् पूर्ववर्ति किन्तु नग्नं शरीरं न शोभते नापि चित्ताकर्षकं भवति अतो वामनः संस्कृते अलङ्करोति प्रसाधयति गुणालङ्कारैः इति वेद्यम् अतो अलङ्कृतं शब्दार्थयुगलम् एव काव्यपदवाचकम् इति स्थिरं पश्चाद्वर्ति वक्रोक्तिजीवितकारोऽपि वामनम् अनुहरति न शब्दस्य रमणीयताविशिष्टस्य केवलस्य काव्यत्वं नाप्यर्थस्य इति वृत्तौ वामनः पुनराह भक्त्या तु शब्दार्थमात्रवचनोऽत्र गृह्यते भक्तिः उपचारो लक्षणा वा भक्त्या उपचारेण लक्षणया वेति भक्तिस्तत्र प्रयुज्यते यत्र मुख्यार्थबाधो भवति मुख्यार्थबाधे सति अन्योऽर्थो लक्ष्यते अत्रापि अलङ्कारात् ग्राह्यम् इति उक्ते काव्यम् इति गम्यत एव तथापि काव्यम् इत्युच्यमानम् अतिरिच्यते इति पुनरुक्तप्रायत्वाद् अनुपयुक्तम् इति मुख्यार्थबाधः अतो लक्षणया अत्र शब्दार्थमात्रवचनः काव्यशब्दः इति अत्र प्रयुक्तस्य अलङ्कारपदस्य कोऽभिप्रायः इति
वामनः तम अभिप्रायम् अपि व्यनक्ति। प्रथमे सूत्रे अलंकारात् इति पदं प्रयुक्तं, तत्र संदेहो जायते यद् अलंकार शब्दोऽयं किं भावसाधनः उत करण साधनः अपि च किं स्वरूपम् अस्य अलंकार शब्दस्य। एतत् सर्वं स्पष्टीकर्तुं वामनः स्वयमेव संदेहम् इमं आक्षिप्य प्रस्तौति द्वितीयं सूत्रम्। कोसौ अलंकार इत्यत आह सौंदर्यमलंकारः इति। अस्य सूत्रस्य कविप्रियावृत्तिस्तु अलंकृतिरलंकारः। करणव्युत्पत्त्या पुनरलंकार शब्दोऽयम् उपमादिषु वर्तते। अयम् अलंकारः कः पदार्थः इत्यस्य प्रश्नस्य उत्तरं सूत्रितं सौंदर्यम् अलंकार इति। सुन्दरशब्दस्य व्यवहारः त्रिषु लिङ्गेषु, अयं सुन्दरः बालकः, इयं सुन्दरी बालिका, इदं सुन्दरं पुष्पम् इति। सुन्दरस्य भावः सौन्दर्यम्। अत्र सौन्दर्यालङ्कारयोर् लिङ्गनिरपेक्षं समानाधिकरणीयम्, अतो अलङ्कारशब्दोऽपि भावे स्यादिति कारणात् वामनः प्राह अलङ्कृतिः अलङ्कारः। अलङ्कृतिः अलङ्करणं, सौन्दर्यम् अलङ्करणम्। एवं हि अलङ्कारशब्दोऽयं भावसाधनरूपा अलङ्कृतिः एव। भावसाधनः खलु अयम् अलङ्कारशब्दः। वस्तुतः सौन्दर्यं भाव एव। सौन्दर्यं नाम अनिर्वचनीयं तत्त्वम्, अनाख्येयं शब्दैः। भावरूपमिदं केवलम् अनुभवगम्यं। सौन्दर्यम् इत्थं सौन्दर्यम् एव, सौन्दर्यम् ईदृशम् इति कथं वक्तुं शक्यते। न कोऽपि केनापि प्रकारेण सौन्दर्यम् आख्यातुं समर्थः। अतो अभिव्यक्तये करणव्युत्पत्त्या साधनीयम् इदम्। अलङ्क्रियते अनया इति अलङ्कृतिः, अलङ्क्रियते अनेन इति अलङ्कारः, एवम् अलङ्कृतिरेव अलङ्कारः। एतस्मात् कारणाद् वामनः प्रतिपादयति करणव्युत्पत्त्या पुनः अलङ्कारशब्दः अयम् उपमादिषु वर्तते इति। साधकतमं करणम् इति व्याकरणे स्वीकृतम्। एवं हि सौन्दर्यस्य साधकतमं करणम् अलङ्कारः। उक्तं हि हारादिवद् अलङ्कारास्ते अनुप्रासोपमादयः। अस्या उक्तेर्मूले वामनस्य इदं वचनम् एव। अतोऽयम् अलङ्कारशब्दः करणभूतः उपमादिषु प्रयुज्यते, यथा अनुप्रासालङ्कारः, यमकालङ्कारः, उपमालङ्काराः इति अनेके अलङ्काराः। वामन कृतम् इदं सूत्रं सौन्दर्यमलङ्कारः सौन्दर्यशास्त्रस्य मूलम्। आचार्यवामनस्य प्रतिष्ठा सौन्दर्यशास्त्रस्य उद्भावक इति विश्रुता। यत् सौन्दर्यम् अलङ्कार इत्युक्तं तत् कथं सम्पादनीयम् इति उपायं प्रस्तौति अत्र आचार्यवामनः। अनेन सूत्रेण स दोषागुणालङ्कार हानादानादाभ्याम् इति। अस्य कविप्रियावृत्तिस्तु स खलु अलङ्कारो दोषहानात् गुणालङ्कारादानाच्च सम्पाद्यः कवेः। सूत्रं वृत्तिश्च विमृश्यते स इति। स सौन्दर्यरूपो अलङ्कारो दोषाणां परित्यागेन गुणालङ्काराणाञ्चोपादानेन सम्पादनीयः। अत्र खलु इत्यस्य प्रयोगो निश्चयार्थे कृतः। प्रथमं सूत्रस्य पदावली विवेच्य गुणाश्च अलङ्काराश्चेति गुणालङ्काराः, दोषाश्च गुणालङ्काराश्चेति दोषगुणालङ्काराः इति। हानञ्च आदानञ्चेति हानादाने, दोषगुणालङ्काराणां हानादाने ताभ्यां दोषाणां हानं परित्यागः, गुणालङ्काराणाम् आदानम् उपादानम् इति यथासङ्ख्यः सम्बन्धः। लोकेऽपि प्रथमम् अनिष्टनिवारणं ततो अभीष्टयोजनं ग्रहणं वेति नीतिव्यवहारः। स एवात्र काव्येऽपि समनुवर्तते। एवं कविभिः सप्रयत्नं दोषनिवारणं कर्तव्यं, ततो निर्दुष्टे शब्दार्थरूपे काव्यशरीरे सौन्दर्याधानाय गुणालङ्काराः प्रयोक्तव्याः। काव्ये सौन्दर्यं दोषहानेन गुणालङ्कारादानेन आपद्यते, किन्तु यदुक्तं दोषहानं गुणादानं कर्तव्यं नियमात् कृतौ कामाचारः पुनः प्रोक्तो अलङ्कारेषु मनीषिभिः इत्यनेन काव्ये अलङ्काराणां
उपमादीनां नियतोपस्थितिर्न काम्यते। काव्ये निर्दोषता सगुणता च स्याद् इति सर्वे स्वीकुर्वन्ति, किन्तु अलंकार विषये नैकमत्यं। यद्यपि योऽलंकारवादिनी जयदेव प्रभृतयः यद्यपि ये अलंकारवादिनो जयदेव प्रभृतयः ते अलंकारं विना काव्यस्य कल्पनाम् एव न कुर्वन्ति। यथोक्तं जयदेवेन मम्मट्यस्य अनलंकृति पुनः कापि इत्यस्य टीकायां। काव्ये निर्दोषता सगुणता च स्याद् इति सर्वैः कविभिः स्वीकृतम्। अलंकार विषये ऐकमत्यं नास्ति, यथा अत्र जयदेव विषये मया कथितं। केचन मम्मट प्रभृतयः आचार्याः सर्वत्र सालंकारो क्वचित् तु अलंकार विरहेपि न काव्यत्वहानिः इति मतं पुरस्कुर्वन्ति। अर्थात् काव्यम् अलंकार विरहात् अकाव्यं न स्याद् इति तेषाम् अभिमतम्। किन्तु अत्र प्रश्नः सौन्दर्यस्य न तु काव्यमात्रस्य, अपि च न हि गुणानाम् अभावो दोषः अथवा दोषाणाम् अभावो गुणः, न हि द्वयोरन्योन्याश्रयत्वं। सति दोषे गुणः, सति गुणे दोषो भवितुम् अर्हति, न परस्परं तौ बाधेते। यथा निर्मले वस्त्रे वर्णादीप्तिरधिकतरं प्रखरा विभाति, तथैव अनुवद्ये काव्ये गुणो अधिकतरं चकास्ति। अतो दोषहानपूर्वकं गुणाधानम् अवश्यमेव कर्तव्यं। गुणाः सौन्दर्याधायका, अलंकारास्तु तद् उत्कर्षहेतवः प्रोक्ताः। अतः दोषगुणालंकारहानादानाभ्यां कवेस्तद् उज्ज्वलः सौन्दर्यरूपोऽलंकारः सम्पाद्यः। यतो हि सौन्दर्यं सर्वैः काम्यं, सर्वेषाम् एव अभिप्रेतं। दोषं गुणालंकारौ च हानादानाय कथं विजानीयाद् इति निर्दिशति वामनः अग्रिमेण सूत्रेण। तत्सूत्रम् अस्ति शास्त्रतस्ति लघुतमं सूत्रम् इदम्। अस्य वृत्तिः वर्तते कविप्रिया वामनकृता, ते दोषगुणालङ्कारहानादाने शास्त्राद् अस्मात्। शास्त्रतो हि ज्ञात्वा दोषान् जह्याद् गुणालङ्कारांश्च आददीत् इति। अथ सूत्रं वृत्तिश्च विमृश्यते। शासनात् शास्त्रं, बहूनि सन्ति शास्त्राणि, ये विषयास्तेषां तेषां शास्त्राणि भवन्ति। शास्त्रमेव प्रमाणं, ज्ञाता ज्ञात विषयेषु शास्त्रम् एव प्रमाणं भवितुम् अर्हति। यथोक्तं भगवता वासुदेवेन श्रीमद्भगवद्गीतायां, तस्मात् शास्त्रं प्रमाणं ते कार्याकार्यव्यवस्थितौ ज्ञात्वा शास्त्रविधानोक्तं कर्म कर्तुमिहार्हसि इति। शास्त्रमेव निर्दिशति अमुक विषये किं करणीयं, किं च अकरणीयं, कः ग्राह्यः, कः त्याज्यः। अतः शास्त्रानुपालनेनैव लोकमर्यादा तिष्ठति, न स्वेच्छाचारेण। अत्र निर्दिष्टं शास्त्रं काव्यशास्त्रम् इति ज्ञेयं। शास्त्रतः इत्यत्र पञ्चम्यास्तसिल्, हेतौ च पञ्चमी, अतो हेत्वर्थे तसिल् प्रत्ययः। शास्त्रतो अर्थात् शास्त्रात्, अस्मात् काव्यशास्त्रात्। दोषगुणालङ्काराः काव्यगता विषया, अतो अत्र काव्यशास्त्रस्यैव शासनविधिर्विज्ञेयः। एवं हि काव्यशास्त्रतो विजानीयात् को दोषः, को गुणः, कश्चालङ्कारः इति। एतेषु कस्त्याज्यः, कश्च ग्राह्यः इति शास्त्रविधानत एव विज्ञेयः, न त्वत्र कामचारः करणीयः। यतो हि केचन दोषा अपि रसविशेषेषु न त्याज्या अपि तु ग्राह्या एव, यथा रौद्रादिषु रसेषु ओजः प्रभृतिगुणेषु श्रुतिकटुवर्णाः टादयः न त्याज्याः अपि तु ग्राह्या एव। अतो वामनः प्राह, शास्त्रतस्ते न खलु पेक्षणीयं शास्त्रं, काव्यशास्त्राद्यवेक्षणादिति सत्काव्यनिर्माणाय कविभिः शास्त्रं पठनीयं, मननीयं, सुष्ठु च ज्ञातव्यम् एव। एवं हि काव्यशास्त्रं साधु अधीत्य तत्त्वानि च सम्प्रधार्य दोषा अपाकरोति, गुणालङ्कारांश्च गृह्णाति कविः। अथ आचार्यवामनः काव्यस्य किं प्रयोजनं भवतीति विषये
काव्यस्य प्रयोजनं निरूपयति। सालंकारस्य काव्यस्य किं फलं प्रयोजनं वा यद् उद्दिश्य एतत् काव्यालंकार सूत्रम् इति काव्यशास्त्रस्य ग्रंथो निर्मीयत इति जिज्ञासायाम् उत्तरम् उपन्यस्यति वामनः सूत्रात्मकं। काव्यं सद् दृष्टादृष्टार्थं प्रीतिकीर्तिहेतुत्वात्। अस्य सूत्रस्य वृत्तिस्तु कविप्रिया वामनेन कृता एवमस्ति। काव्यं सत् चारु दृष्टप्रयोजनं प्रीतिहेतुत्वात्, अदृष्टप्रयोजनं कीर्तिहेतुत्वात्। अत्र श्लोकाः: प्रतिष्ठां काव्यबन्धस्य यशसः सरणिं विदुः अकीर्तिवर्तिनीं त्वेवं कुकवित्वविडम्बनां, कीर्तिं स्वर्गफलाम् आहुः आसंसारं विपश्चितः अकीर्तिं तु निरालोक नरकोद्देशदूतिकां। तस्मात् कीर्तिमुपादातुम् अकीर्तिं च निबर्हितुं काव्यालङ्कारसूत्रार्थः प्रसाद्यः कविपुङ्गवैः। अत्र प्रथमं तावत् सूत्रार्थः प्रतिपाद्यते। प्रीतिः आनन्दः, कीर्तिः यशः। प्रीतिकीर्तिहेतुत्वात् लोके आनन्दकारणात्, गते सति परलोके यशः कारणात् सत् काव्यं चारुतमं कविकर्म दृष्टार्थम्। ऐहलौकिकप्रयोजनम् अदृष्टार्थं पारलौकिकप्रयोजनं च फलरूपत्वेन साधयति। सत् काव्यं सहृदय मनः प्रीतये भवति। एतत् काव्यस्य दृष्टं प्रत्यक्षं प्रयोजनं सत् काव्यं तत्कवेः यशसे अपि भवति। एतत्तु काव्यस्य अदृष्टम् अप्रत्यक्षं परोक्षं वा प्रयोजनम्। आचार्यवामननिर्दिष्टं प्रयोजनं संक्षिप्ततमं प्रतीयते। वामनो अस्मिन् प्रसंगे लोकत्रयं प्रस्तुतवान्। श्लोकानाम् अभिप्रायस्तु एवं वर्तते: सत्काव्यनिर्माणं यशसो वाप्तेर्मार्गस्तथा च कुकवित्वम् असत्काव्यनिबन्धनम् अपयशसो मार्गः प्रोक्तः। सुकविः प्रशंसितो भवति, कुकविश्च निन्दितो भवति। यावत् संसारः प्रवर्तते तावत् कीर्तिः अक्षुण्णा तिष्ठति। सा कीर्तिः स्वर्गफलप्रदेति विद्वांसः प्राहुः। एतद् विपरीतम् अकीर्तिस्तु तमसाच्छन्नस्य नरगस्य मार्गं दिशति, तमोमये नरके पातयति इति अर्थः। अतएव यशोर्जनाय अपयशो वर्जनाय च अर्थात् सत्काव्यकरणाय सत्कविभिः अस्य काव्यालङ्कारसूत्र प्रतिपादितार्थस्य प्रसादनं मनोयोगतो अध्ययनम् अनुशीलनं च अवश्यमेव कर्तव्यम्। वामनप्रणीतोऽयं ग्रन्थः सत्काव्यनिर्मितिमार्गस्य श्रद्धेयगुरुवन् निर्देशक इति तात्पर्यम्। अनेनैतत् प्रतीयते यदेते श्लोकाः वामनेनैव निर्मिताः सन्ति। आचार्यवामनस्य पूर्ववर्तिभिः आचार्यैरपि काव्यस्य प्रयोजनं निर्दिष्टम्। भरतमुनिना तु नैकानि प्रयोजनानि नाट्यस्य काव्यस्य समुपदिष्टानि। तानि प्रयोजनानि सन्ति हितोपदेशजननं, विश्रान्तिजननं, धर्म्यं, यशस्यम्, आयुष्यं, हितं, बुद्धिविवर्धनं, लोकोपदेशजननं च। आचार्यभामहोऽपि काव्यप्रयोजनं निर्दिष्टवान्। धर्मार्थकाममोक्षेषु वैचक्षण्यं कलासु च करोति कीर्तिं प्रीतिं च साधुकाव्यनिबन्धनम् अथवा साधुकाव्यनिषेवणम्। भामः प्रतिपादितकाव्यप्रयोजनं निरीक्ष्य स्पष्टमिदं ज्ञायते यद् वामनेन दुग्धात् नवनीतमिव भामहस्य काव्यप्रयोजनेभ्यः कीर्तिं प्रीतिम् इति प्रयोजनद्वयम् आहृतम्। असन्दिग्धम् इदं तथ्यं वामनो अपि अस्वीकर्तुं न शक्नोति। एवमेव सत्काव्यनिबन्धनात् कीर्तिः, कुकाव्यात् अकीर्तिः इति एतद् विषयकं यत् श्लोकपञ्चकं भामहो अस्मिन् प्रसंगे प्रस्तुतवान् तस्यैव भावं निष्कृष्य वामनोऽपि तदाशययुतं श्लोकत्रितयं तस्मिन्नेव प्रसंगे स्वयं निर्माय उपस्थापितवान्। अहो आहरणकौशलं वामनस्य। आनन्दो यशश्च मुख्ये प्रयोजने काव्यस्य इति परिवर्तिभिः मम्मटप्रभृतिभिः आचार्यैः अङ्गीकृते। काव्यं यशसे सद्यः परनिर्वृत्ते इति कालिदासादीनाम् इव यशः इति चोक्त्वा आचार्यमम्मटोऽपि
प्रयोजनद्वयम् एतत् प्रामुख्येन प्रतिपादितवान् इति। प्रियाः छात्राः, अस्मिन् पाठ्यांशे आचार्य वामनकृतस्य काव्यालङ्कारसूत्रस्य प्रथमाधिकरणस्य यः प्रथमोऽध्यायः, तस्य अध्यायस्य वस्तु प्रस्तुतम्। अस्मिन् अध्याये यस्य नामकरणम् आचार्यवामनः प्रयोजनस्थापना इति कृतं, तस्मिन् अध्याये सर्वप्रथमं तेन मङ्गलाचरणं विहितम्। मङ्गलाचरणे सः परमं ज्योतिः प्रणमति, न तु कमपि अन्यं देवम्। एतत् परमं ज्योतिः तेन स्पष्टमेव दण्डीकृतात् काव्यादर्शात् एव गृहीतम्। मङ्गलाचरणं कृत्वा आचार्यवामनः स्वकाव्यस्य निर्माणप्रयोजनम् अपि प्रस्तौति। प्रयोजनं तु महन् महत्त्वं धत्ते, यतो हि प्रयोजनमूलं हि सर्वाणि कार्याणि भवन्ति। प्रसिद्धम् अस्ति लोके, प्रयोजनम् अनुद्दिश्य न मन्दोऽपि प्रवर्तते। कोऽपि मन्दः अपि विना प्रयोजनं विचार्य कस्मिंश्चित् कार्ये न प्रवृत्तो भवति। अतः यदि कश्चित् कमपि ग्रन्थं निर्माति, तस्य ग्रन्थस्य निर्माणे अपि किमपि प्रयोजनं भवत्येव। अतः अत्रापि वामनेन प्रथमे अध्याये प्रयोजनस्य स्थापना कृता। भवतूनां प्रयोजनम् अस्य काव्यालङ्कारसूत्रस्य, किन्तु तत् प्रयोजनं तु आचार्यवामनेन काव्यस्य एव विहितम्। यतो हि काव्यस्य काव्यशास्त्रस्य अन्योन्यसम्बन्धः प्रसिद्ध एव, अतः काव्यस्य यत् प्रयोजनं भवति तदेव प्रयोजनं काव्यशास्त्रस्यापि। अतः सुसिद्धं यत् वामनेन कृतं प्रयोजनं तस्य काव्यालङ्कारसूत्रस्यापि अस्ति। अस्मिन् प्रथमे अध्याये वामनेन सौन्दर्यम् अलङ्कारः इति उक्त्वा सौन्दर्यस्य स्थापना कृता। अनेन सूत्रेण आचार्यवामनस्य प्रसिद्धिः सौन्दर्यशास्त्रस्य उद्भावकरूपेण प्रथिता। अयं प्रथमः आचार्यः यः अलङ्कारस्य व्यापकम् अर्थं गृहीत्वा सौन्दर्यम् इति प्रतिपादितवान्। काव्यं कथं ग्राह्यं भवति इत्यस्मिन् विषये आचार्यवामनः कथयति यत् काव्यम् अलङ्कारात् एव ग्राह्यं भवति। अयम् अलङ्कारः कः? तत्तु प्रतिपादयति, तत्तु सौन्दर्यमेव। अलङ्कारः सौन्दर्यमेव। सौन्दर्यं कस्मै न रोचते? अतः यस्मिन् काव्ये सौन्दर्यं भवति, अर्थात् अलङ्कारयुतं यत् काव्यं, तत् सर्वैः सहृदयैः रसिकैः काव्यज्ञैः ग्राह्यं ग्रहणकर्तुं योग्यं भवति इति। अन्ते च स काव्यस्य प्रयोजनम् अपि प्रतिपादयति। स्पष्टरूपेण वामननिर्दिष्टं प्रयोजनम् आचार्यभामहात् एव गृहीतं, यतोहि भामहोऽपि कीर्तिं प्रीतिम् इति प्रयोजनद्वयं स्वकाव्यालङ्कारे गृह्णाति। तत् एव आहृत्य वामनेन काव्यस्य प्रयोजनं कीर्तिः प्रीतिः च प्रतिपादितम्। कीर्तिः यशः, स एव सर्व एव यशः कामी भवति। यशोऽपि कस्मै न रोचते? सर्वेषाम् अभिलाषा भवति यदहं यशस्वी भवामि। अतः सौन्दर्ययुतं काव्यं तत् कवये यशः प्रददाति। कीर्तिश्चापि
कवेः सहृदयाय च प्रददाति। काव्यस्य श्रवणेन, काव्यस्य पठनेन, काव्यस्य अध्ययनेन अवश्यमेव यत् सः तत् काव्यं सौन्दर्ययुतं भवति, रसभावभरं भवति, अवश्यमेव आनन्दो जायते इत्यत्र न कोऽपि संशयः। प्रिया छात्राः, अस्मिन् पाठ्यांशे मया आचार्यवामनकृतस्य काव्यालङ्कारसूत्रस्य प्रथमाध्यायस्य यानि यानि तत्त्वानि प्रतिपादितानि तानि भवद्भिः मनोयोगेन श्रुतानि। अतो भवन्तः सर्व इव धन्यवादस्य पात्राणि सन्ति।